गजाननं भूतगणादिसेवितं कपित्थजम्बूफलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। ॐ महिम्नः पारन्ते परमविदुषो यद्य सदृशी स्तुतिर्ब्रह्मादीनामपि तदवसन्नास्त्वयि गिरः अथा वाच्यः सर्वः स्वमतिपरिणामावधिगृह्णन् ममाप्येष स्तोत्रे हरनिरपवादः परिकरः अतीतपन्थानं तव च महिमा वाङ्मनसयो रतद्व्यावृत्याय चकितमभिधत्ते श्रुतिरपि सकस्य स्तोतौ यः कतिविधगुणः कस्य विषयः पदे त्वर्वाचीने पतति न मनः कस्य न वचः मधुस्फीता वाचः परममृतं निर्मितवत स्तव ब्रह्मन् किं वा गपिसुरगुरोर्विस्मयपद मम त्वेतां वाणीं गुणकथनपुण्येन भवतः पुनामीत्यर्थेऽस्मिन् पुरमथनबुद्धिर्व्यवसिता तवैश्वर्यं यत्तत् जगदुदयरक्षा प्रलयक्रयीवस्तु व्यस्तं तिसृषु गुणभिन्नासु तनुषु अभव्यानामस्मिन् वरदरमणीयामरमणीं विहन्तुं याक्रोशीं विदधतैहैके जडधियः किमीह किङ्कायः स खलु किमुपायस्त्रिभुवनं किमाधारो धाता सृजति किमुपादानयति च अतर्क्यैश्वर्ये त्वयि यनवसरदोस्थो हतधियः कुतर्कोऽयं कांश्चित् मुखरयति मोहाय जगतः अजन्मानो लोका किमवयववन्तोऽपि जगता मधिश्चातारं किं भवविधिरनादृत्य भवति अनीशो वा कुर्यात् भुवनजनने कः परिकरो यतो मन्दास्त्वां प्रत्यमरवरसंशेरतैमे त्रयी साङ्ख्यं योगः पशुपतिमतं वैष्णवमिति प्रभिन्ने प्रस्थाने परमिदमदः पथ्यमिति च रुचीनां वैचित्र्यात् ऋजुकुटिलनानापथजुषा नृणामेको गम्य त्वमसि पयसा वर्णवैव महोक्षकट्वाङ्गं परशुरजिनं भस्मपणिनः कपालं चेदीयत् तव वरदतन्त्रोपकरणं सुरास्तां तां वृद्धिं विदधति भवद्भ्रूप्रणिहितं न हि स्वात्मा रामं विषयमृगतृष्णा भ्रमयति ध्रुवं कश्चित् सर्वं सकलमपरस्त्वध्रुवमिदं परो ध्रुव्याध्रुव्ये जगति गदति व्यस्तविषये समस्तेऽप्येतस्मिन् पुरमथनतैर्विस्मितैव स्तुवञ्जिहरेमि त्वां न खलु
मुकरता तवैश्वर्यं यत्नात् यदुपरिविरिञ्चिर्हरिरद परिच्छेत्तुं याता वनलमनलस्कन्धवपुष ततो भक्ति श्रद्धा भरगुरुगृणद्भ्यां गिरिशय स्वयं तस्थेताभ्यां तव किमनुवृत्तिर्न फलति अयज्ञादापाद्य त्रिभुवनमवैरौयतिकरम् दशास्यो यद्बाहो न भृतरणकण्डोपरवशात् शिराः पद्मश्रेणी रचितचरणाम्बोरुहबले स्थिरायास्तद्भक्ते स्त्रिपुरहरविस्फूर्जितमिदो अमुष्यत्वत्सेवा समधिगतसारं भुजवनं बलात् कैलासेऽपि त्वदधिवसतौ विक्रमयतः अलभ्या पाताले प्यलसचलिताङ्गुष्ठशिरसि प्रतिष्ठा त्वय्यासि ध्रुवमुपचितो मुह्यति खलः यदृद्धिं सूत्रां नो वरद परमोच्चैरपि सति मदश्चक्रे बाणः परिजनविधेयस्त्रिभुवनः न तच्चित्रं तस्मिन् वरिवसितरी त्वच्चरणयोर्न कस्याप्युन्नत्यै भवति शिरसस्त्वय्यवनतिः अकाण्ड ब्रह्माण्ड क्षयचकितदेवासुरकृपा विधेयस्यासीद्य स्त्रिनयनविषं संहृतवतः सकल्माषः कण्ठे तव न कुरुते न श्रियमो विकारोऽपि श्लाघ्यो भुवनभयभङ्गौ व्यसनिनः असिद्धार्थानैव क्वचिदपि स देवासुरनरे निवर्तन्ते नित्यं जगति जयिनो यस्य विशिखाः सपश्यमीशत्वा नितरसुरसाधारणमभूत् स्मर स्मर्तौ यात्मा नैव शिशुपथ्यः परिभवः महीपादाघातात् प्रयति सहसा संशयपदम् पदं विष्णोर्भ्रम्य भुजपरिघरग्नग्रगणम् मुहुर्द्यौर्द्यौस्थ्यं या त्यनिभृतजटा ताडिततटा जगद्रक्षायै त्वं नटसि ननु वामैव विभुता वियद्यापीतारा गणगुणितफेनोद्गमरुचिः प्रवाहो वाराम्य पृषतलघुदृष्ट शिरसि ते जगद्दीपाकारं जलधिवलयं तेन कृतमे त्यनेनैवोन्नेयं धृतमहिम दिव्यं तव वपो रथक्षोणीयन्त शतधृतिरगेन्द्रो धनुरथ रथाङ्गे चन्द्रार्को रथचरणपाणिशरयिति धिदक्षोस्ते कोऽयं त्रिपुरतृणमाडम्बरविधेयै क्रीडन्त्यो न खलु परतन्त्रा प्रबुधियः हरिस्ते साहस्रं कमलबलिमाधाय पदयो यदेको नेतस्मिन् निजमुदहरनेत्रकमल गतो भक्त्योद्रेकः परिणतिमसौ चक्रवपुषा त्रयाणां रक्षायै
त्रिपुरहर जागर्ति जगता क्रतौ सुप्ते जाग्रत् त्वमसि फलयोगे क्रतुमताम् क्व कर्म प्रध्वस्तम् फलति पुरुषाराधनमृते अतस्त्वां सम्प्रेक्ष्य क्रतुषु फलदान प्रतिभुवो श्रुतौ श्रद्धां बद्ध्वा कृतपरिकरः कर्मसु जनः क्रियादक्षो दक्षः क्रतुपतिरधीशस्तनुभृता ऋषीणामार्तिज्यम् शरणदसदस्यासुरगणाः क्रतुभेषस्त्वतः क्रतुफलविधानव्यसनिनो ध्रुवं कर्तुः श्रद्धा विधुरमविचाराय मखा प्रजानाथं नाथ प्रसभमभिकं स्वां दुहितरं गतं रोहिद्भूता रिरमयिषु मृष्यस्य वपुषा धनुष्पाणिर्यातम् दिवमपि सपत्राकृतममो त्रसन्तान्तेऽद्यापि त्यजति न मृगौ व्याधरभसः स्वलावण्याशंसा धृतधनुषमनाय कृणव पुरः क्लृष्टं दृष्ट्वा पुरमथन पुष्पायुधमपि यदि स्त्रैणं देवी यमनिरतदेहार्धघटना दवैति त्वामधा बत वरदमुग्धा युवतयः श्मशानेष्वा क्रीडा स्मरहर पिशाचा सहचरा चिताभस्मालेपः स्रगपिण्डकरोटी परिकरः अमङ्गल्यं शीलं तव भवतु नामैवमखिलम् तथापि स्मरतॄणां वरद परमं मङ्गलमसि मनः प्रत्यक्षिते सविधमवधायात्तमरुतः प्रहृष्यद्रोमाणः प्रमदसलिलोत्सङ्गितदृशः यदा लोक्यालादम् हृदयिव निमज्जामृतमये दधत्यन्तस्तत्त्वं किमपि यमिनस्तत् किल भवा त्वमर्कस्त्वं सोम त्वमसि पवनस्त्वं हुतवः त्वमापस्त्वं व्योम त्वमुदरणिरात्मा त्वमिति च परिच्छिन्नामेवं त्वयि परिणता बिभ्रतु गिरं न विद्मस्तत्त्वं वयमिह तु यत्त्वं न भवसि त्रयीं तिस्रो वृत्ति त्रिभुवनमतो द्विनपि सुरा नकाराद्यैर्वर्णे स्त्रिभिरभिदधतीर्णविकृति तुरीयं ते धाम ध्वनिभिरवरुन्धानमणुभिः समस्तं यस्तं त्वां शरणदगृणात्योमिति पदम् भवः शर्वो रुद्रः पशुपतिरथो ग्रहसः महां तथा भीमेशाना द्वितीयदभिधानाष्टकमिदम् अमुष्मिन् प्रत्येकं प्रविचरति देवश्रुतिरपि प्रियायास्मै धाम्ने प्रणिहितनमस्योऽस्मि भवते नमो निर्दिष्ठाय दवदविष्ठाय च नमो नमः क्षोदिष्ठाय स्मरहरमहिष्ठाय च नमः नमो वशिष्ठाय त्रिनयनयविष्ठाय च नमो नमः सर्वस्मै ते तदिदमिति सर्वाय च नमः।
बहुलरजसे विश्वोत्पत्तौ भवाय नमो नमः प्रबलतमसे तत्संहारे हराय नमो नमः जनसुखकृते सत्त्वोद्रिक्तौ मृडाय नमो नमः प्रमहसि पदे निस्त्रैगुण्ये शिवाय नमो नमः कृशपरिणति चेतः क्लेशवश्यं क्वचेदं क्वच तव गुणसीमा लङ्घिनी शश्ववृद्धिः इति चटितमं वन्दे कृत्यमां भक्तिरारात् वरदचरणयोस्ते वाक्यपुष्पोपहारम् असितगिरिसमं स्यात् कज्जलं सिन्धुपात्रे सुरतरुवरशाखा लेखनी पत्रमूर्वी लिखति यदि गृहीत्वा शारदा सर्वकालं तदपि तव गुणानाम् ईशपारं न याति असुरसुरमुनीन्द्रे गर्जितस्येन्दुमूले ग्रथितगुणमहिम्नो निर्गुणस्येश्वरस्य सकलगणवरिष्ठः पुष्पदन्ताभिधानो रुचिरमलधुरेतैः स्तोत्रमेतच्चकार अहर हर नवद्यम् दुर्जटे स्तोत्रमेत पठति परमभक्त्या शुद्धचित्तः पुमान्यः स भवति शिवलोके रुद्रतुल्यस्ततात्र प्रचुरतरधनायुः पुत्रवान् कीर्तिमाश्च दीक्षादानं तपस्तीर्थ स्नानं यागादिका क्रियाः महिम्नस्तव पाठस्य कलां नार्हन्ति षोडशी आसमाप्तमिदं स्तोत्रं सर्वमीश्वरवर्णनम् अनौपम्यं मनोहारी पुण्यं गन्धर्वभाषितं महेशान्नापरो देवो महिम्नो नापरा स्तुतिः अघोरान्नापरो मन्त्रो नास्ति तत्त्वं गुरोः परम् कुसुमदशन नामा सर्वगन्धर्वराजः शिशुशशिधर मौले देवदेवस्य दासः सखलु निजमहिम्ना भ्रष्ट एवास्य रोषात् स्तवनमिदमकाशी दिव्यदिव्यं महिम्नः सुरवरमुनिपूज्यं स्वर्गमोक्षैकहेतुं पठति यदि मनुष्यः प्राञ्जलिर्नान्यचेतः व्रजति शिवसमीपं किन्नरैस्तूयमानः स्तवनमिदममोघम् पुष्पदन्तप्रणीतम् श्रीपुष्पदन्तमुखपङ्कजनिर्गतेन स्तोत्रेण किल्बिषहरेण हरप्रियेण कण्ठस्थितेन पठितेन समाहितेन सुप्रीणितो भवति भूतपतिर्महेशः इत्येषा वाङ्मयी पूजा श्रीमच्छङ्करपादयोः अर्पिता तेन देवेशः प्रीयतां मे सदा शिवः यदक्षरं पदं भ्रष्टं मात्राहीनं च यद्भवेत् तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर तत्सर्वं क्षम्यतां देव प्रसीद परमेश्वर। इति श्रीपुष्पदन्ताचार्य विरचितं श्रीशिवमहिम्नस्तोत्रं सम्पूर्णम्।